दुर्गास्तोत्रं श्री गणेशाय नमः। श्री दुर्गायै नमः। नारायण उवाच। पुरास्तुता सा गोलोके कृष्णेन परमात्मना सम्पूज्य मधुमासे च सम्प्रीते रासमण्डले मधुकैटभयोर्युद्धे द्वितीये विष्णुना पुरा तत्रैव काले सा दुर्गा ब्रह्मणा प्राणसङ्कटे चतुर्थे संस्तुता देवे भक्त्या च त्रिपुरारिणा पुरा त्रिपुरयुद्धे च महाघोरतरे मुने पंचमे संस्तुता देवे वृत्रासुरवधे तथा शक्रेण सर्वदेवैश्च घोरे च प्राणसङ्कटे तदा मुनीन्द्रैर्मनुभिर्मानवैः सुरथादिभिः संस्तुता पूजिता सा च कल्पे कल्पे परात्परा स्तोत्रं च श्रूयतां ब्रह्मन् सर्वविघ्नविनाशकं सुखदं मोक्षदं सारं भवसंतारकारणं। श्रीकृष्ण उवाच। त्वमेव सर्वजनने मूलप्रकृतिरीश्वरे त्वमेवाद्या सृष्टिविदौ स्वेच्छया त्रिगुणात्मिका कार्यार्थे सगुणा त्वञ्च वस्तुतो निर्गुणा स्वयं परब्रह्म स्वरूपा त्वं सत्या नित्या सनातने तेजस्वरूपा परमा भक्तानुग्रह विग्रह सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा सर्वबीज स्वरूपा च सर्वपूज्या निराशया सर्वज्ञा सर्वतो भद्रा सर्वमंगलमंगला सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणी सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविने त्वं स्वाहा देवदाने च पितृदाने स्वधा स्वयं दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणे निद्रा त्वं च दया त्वं च तृष्णा त्वं चात्मनः प्रिया क्षुत्शान्तिः शान्तिरेषा च कान्तिः सृष्टिश्च शाश्वती श्रद्धा पुष्टिश्च तन्द्रा च लज्जा शोभा दया तथा सतां सम्पत्स्वरूपा श्रीर्विपते रचतामिह प्रीतिरूपा पुण्यवतां पापिनां कलहाङ्कुरा शश्वत्कर्ममयी शक्तिः सर्वदा सर्वजीविनां देवेभ्यः स्वपदो दात्रे धातुर्दात्रे कृपामये हिताय सर्वदेवानां सर्वासुरविनाशिने योगनिद्रा योगरूपा योगदात्री च योगिनां सिद्धिस्वरूपा सिद्धानां सिद्धिदा सिद्धयोगिने ब्रह्माणे माहेश्वरे च विष्णुमाया च वैष्णवे भद्रदा भद्रकाले च सर्वलोकभयङ्करे ग्रामे ग्रामे ग्रामदेवे गृहदेवे गृहे गृहे सतां कीर्तिः प्रतिष्ठा च निन्दा त्वमसतां सदा महायुद्धे महामारे दुष्टसंहाररूपिणे रक्षास्वरूपा शिष्टानां माते वाहितकारिणे वन्द्या पूज्या स्तुता त्वं च ब्रह्मादीनां च सर्वदा ब्रह्मण्यरूपा विप्राणां तपस्या च तपस्विनां विद्या विद्यावतां त्वं च बुद्धिर्बुद्धिमतां सतां मेधा स्मृतिस्वरूपा च प्रतिभा प्रतिभावतां राज्ञं प्रतापरूपा च विषां वाणिज्यरूपिणे सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने तथान्ते त्वं महामारे विश्वे विश्वस्य विश्वपूजिते। कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी। दुरत्यया मे माया त्वं यया सम्मोहितं जगत् यया मुग्धो हि विद्वांस मोक्षमार्गं न पश्यति। इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनं पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छिता। वन्द्या च काकवन्द्या च मृतवत्सा च दुर्भगा श्रुत्वा स्तोत्रं वर्षमेकं सुपुत्रं लभते ध्रुवम्। कारागारे महाघोरे यो बद्धो दृढबन्धने श्रुत्वा स्तोत्रं मासमेकं बन्धनान्मुच्यते ध्रुवम्। यक्ष्मग्रस्तो गलत्कुष्ठे महाशूले महाज्वरे श्रुत्वा स्तोत्रं वर्षमेकं सद्यो रोगात् प्रमुच्यते। पुत्रभेदे प्रजाभेदे पत्नीभेदे च दुर्गता श्रुत्वा स्तोत्रं मासमेकं लभते नात्र संशय। राजद्वारे श्मशाने च महारण्ये रणस्थले हिंस्रजन्तो समीपे च श्रुत्वा स्तोत्रं प्रमुच्यते। गृहदाहे च दावाग्नौ दस्युसैन्यसमन्विते स्तोत्रश्रवणमात्रेण लभते नात्र संशय। महादरिद्रो मूर्खश्च वर्षं स्तोत्रं पठेत्तु या विद्यावान् धनवांश्चैव स भवेन्नात्र संशय। इति ब्रह्मवैवर्ते दुर्गास्तोत्रं सम्पूर्णम्।